ॐ शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं जाये सर्वविघ्नोपश्यन्तये अयं मुहूर्त तदेव लग्नं सुदिनं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं दैवबलं तदेव लक्ष्मीपतेङ्ग्रियुगं स्मरामि लाभस्तेषां जयस्तेषां कुतस्तेषां पराभव येषामिन्दीवरस्यामो हृदयस्थो जनर्दन आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो न माम्यहं सुमुखश्चैकदन्तश्च कपिलो गजकर्णक लम्बोदरश्च विकटो विघ्नराजोगणाधिपधूमकेतुर्गणाध्यक्ष फालचन्द्रो गजानन वक्रतुण्डसूर्पकर्णो ेरम्बस्कन्दपूर्वज अष्टावष्टौ च नामानि यः पठे विद्यारम्भे विवाहे च प्रवेश निर्गमे तदा सङ्ग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते अभीप्सितार्धसिद्ध्यर्दं पूजितो यः सुरैरपि सर्वविघ्नचिदेतस्मै गणाधिपतयेन्नमः भव सञ्चित पापौ ग विघ्नान्धकारभास्वन्तं विघ्नराजमहं भजे ॐ एकदन्तं सूर्पकर्णं गजवक्त्रं चतुर्भुजं पाशाङ्कुशधरं देवं जाये सिद्धिविनायकम् उत्तमं गणनादस्य व्रतं सम्पत्करं शुभं भक्ताभीष्टप्रदम् तस्मात् ज्यायेत्तं विघ्ननायकं जायेद्गाननं देवं तप्तकाञ्चनसन्निभं चतुर्भुजं महाकायं सर्वाभरणभूषितं श्रीवरसिद्धिविनायकस्वामिने नमः गौरीपुत्र नमस्ते शङ्करप्रियनन्दना गजवक्त्रनमस्तेस्तु सर्वाभीष्टप्रदायका अनादनाद सर्वज्ञा गीर्वानगणपूजिता ॐ गणेशाय नमः ॐ एकदन्ताय नमः ॐ शूर्पकर्णाय नमः ॐ विघ्नराजाय नमः ॐ आकुवाहनाय नमः ॐ हेरम्बाय नमः ॐ लम्बोदराय नमः ॐ गणनादाय नमः ॐ गणेशाय नमः ॐ स्थूलकण्ठाय नमः ॐ स्कन्दाग्रजाय नमः ॐ पाशहस्ताय नमः ं गजवक्त्राय नमः वों विघ्नहन्त्रे नमः वों सूर्पकर्णाय नमः वों फालचन्द्राय नमः वों सर्वेश्वराय नमः वों विघ्नराजाय नमः वों सुमुखाय नमः वो गणाधिपाय नमः वो वुमापुत्राय नमः ॐ गजाननाय नमः ॐ हरसूनवे नमः ॐ लम्बोदराय नमः ॐ गुहाग्रजाय नमः ॐ गजकर्णाय नमः ॐ एकदन्ताय नमः ॐ विकटाय नमः ॐ बिन्नदन्ताय नमः ॐ वटवे नमः ं सर्वेश्वराय नमः वों फालचन्द्राय नमः वों हेरम्बाय नमः वं शूर्पकर्णाय नमः वों सुराग्रजाय नमः वो यभवक्त्राय नमः वों विनायकाय नमः वं सुरसेविताय नमः वों कपिलाय नमः ॐ ीगणेश्वराय नमः ॐ गजाननाय नमः ॐ गणाध्यक्षाय नमः ॐ विघ्नराजाय नमः ॐ विनायकाय नमः ॐ द्वैमातुराय नमः ॐ द्विमुखाय नमः ॐ प्रमुखाय नमः ॐ सुमुखाय नमः ं कृतिने नमः वों सुप्रदीपाय नमः वो सुखनिधये नमः वों सुराज्यक्षाय नमः वं सुरारिज्ञाय नमः वो महागणपतये नमः वों मान्याय नमः ओं महाकालाय नमः वो महाबलाय नमः ं लम्बजटराय नमः वो हेरम्बाय नमः वों ह्रस्वग्रीवाय नमः वो महोदराय नमः वों मदोत्कटाय नमः वों महावीराय नमः वो मन्त्रिणे नमः वों मङ्गलस्वराय नमः वो प्रमदाय नमः वो प्रदमाय नमः ं प्राग्नाय नमः वों विघ्नकर्त्रे नमः वों विघ्नहन्त्रे नमः वो विश्वनेत्रे नमः वों विराट्पतये नमः वों श्रीपतये नमः वों वाक्पतये नमः वं शृङ्गारिणे नमः वो आश्रितवत्सलाय नमः वों शिवप्रियाय नमः ं प्रमुखाय नमः वों शीघ्रकारिणे नमः वो बलाय नमः वो बलोत्थाय नमः वों भवात्मजाय नमः वो पुराणपुरुषाय नमः ओं पूष्णे नमः वो पुष्करोक्षिप्तवारिणे नमः वो अग्रगण्याय नमः ं अग्रपूज्याय नमः वो अग्रगामिने नमः वों मन्त्रकृते नमः वों चामीकरप्रभाय नमः वो सर्वस्मै नमः वों सर्वोपास्याय नमः वो सर्वकर्त्रे नमः वो सर्वनेत्रे नमः वों सर्वसिद्धिप्रसादाय नमः ॐ सर्वसिद्धये नमः ॐ पञ्चहस्ताय नमः ॐ पार्वतीनन्दनाय नमः ॐ प्रभवे नमः ॐ कुमारगुरवे नमः ॐ अक्षोभ्याय नमः ं कुञ्जरासुरभञ्जनाय नमः ॐ प्रमोदात्ताननाय नमः ॐ मोदकप्रियाय नमः ं कान्तिमते नमः वों धृतिमते नमः ॐ कामिने नमः वों कपित्तपनसप्रियाय नमः वं ब्रह्मचारिणे नमः वों ब्रह्मरूपिणे नमः ॐ ब्रह्मविद्यादिदानभुवे नमः ओं जिष्णवे नमः वों विष्णुप्रियाय नमः ं भक्तजीविताय नमः वों जितमन्मदाय नमः वं ऐश्वर्यकारणाय नमः वो ज्यायसे नमः वं यक्षकिन्नरसेविताय नमः वों गङ्गासुताय नमः वों गणाधीशाय नमः वों गम्भीरनिनदाय नमः वों वटवे नमः ं अभीष्टवरदाय नमः वो ज्योतिषे नमः वो भक्तनिदये नमः वों भावगम्याय नमः वं मङ्गलप्रदाय नमः वो अव्यक्ताय नमः वो अप्राकृतपराक्रमाय नमः वं सत्यधर्मिणे नमः वो सखये नमः ॐ सरसाम्बुनिधये नमः ॐ महेशाय नमः ॐ दिव्याङ्गाय नमः वों मणिकिङ्किनीमेकलाय नमः ॐ समस्तदेवतामूर्तये नमः ॐ सहिष्णवे नमः वों सततोत्थिताय नमः ॐ विघातकारिणे नमः ॐ विश्वदृशे नमः ॐ विश्वरक्षाकृते नमः वों कल्याणगुरवे नमः वों उन्मत्तवेषाय नमः वों अपराजिते नमः वों समस्तजगदादाराय नमः वों सर्वैश्वर्यप्रदाय नमः वों आक्रान्तचिदचित्प्रभवे नमः वों विघ्नेश्वराय नमः ॐ श्रीवरसिद्धिविनायकस्वामिने नमः